कैवल्याष्टकं मधुरं मधुरेभ्योऽपि मङ्गलेभ्योऽपि मङ्गलं पावनं पावनेभ्योऽपि हरेर्नामैव केवलम्। आब्रह्मस्तम्भपर्यन्तं सर्वं मायामयं जगत् सत्यं सत्यं पुनः सत्यं हरेर्नामैव केवलं। स गुरुः स पिता चापि सा माता बान्धवोऽपि सः शिक्षयेच्चेत् सदा स्मर्तुं हरेर्नामैव केवलं। निःश्वासे नहि विश्वासः कदा रुद्धो भविष्यति कीर्तनीयमतो बाल्यात् हरेर्नामैव केवलं। हरिः सदा वसेत् तत्र यत्र भागवता जनाः गायन्ति भक्तिभावेन हरेर्नामैव केवलम्। अहो दुःखं महादुःखं दुःखात् दुःखतरं यतः काचार्थं विस्मृतं रत्नं हरेर्नामैव केवलम्। दीयतां दीयतां कर्णो नीयतां नीयतां वचः गीयतां गीयतां नित्यं हरेर्नामैव केवलं। तृणीकृत्य जगत्सर्वं राजते सकलोपरि चिदानन्दमयं शुद्धं हरेर्नामैव केवलम्। इति श्रीकैवल्याष्टकं सम्पूर्णम्।